ततः पदम् ततः पदम् ततः पदम् तत्परिमार्गितव्यम् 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 यस्मिन् गता यस्मिन् गता यस्मिन् गता न निवर्तन्ति भूयः न निवर्तन्ति भूयः न निवर्तन्ति भूयः तमेव चाद्यम् तमेव चाद्यम् तमेव चाद्यम् पुरुषं प्रपद्ये पुरुषं प्रपद्ये पुरुषं प्रपद्ये यतः प्रवृत्तिः यतः प्रवृत्तिः यतः प्रवृत्तिः प्रसृता पुराणी प्रसृता पुराणी प्रसृता पुराणी ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी One must then seek that place from which having gone, one never returns and surrender to the Supreme Being, from whom all activity started from the ancient times.